ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता
ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्यायति
अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः
निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वा सतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वा सतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वा सतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये
अथानस्तुतरा भव उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वा यातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भव उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वा यातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भव उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वा यातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ॐ रात्रि व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भव उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वा यातया
उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ रात्रिव्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयावृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्तावन्न जिज्ञिषे ॐ
रात्री व्याख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोधिता ओर्वप्रा अमर्त्यानिवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरस्वसारमस्कृतोषसं देव्यायति अपेदुहासते तमाः सा नो अद्य यस्या वयन्नितेयामन्न विक्ष्महि वृक्षेण वासतिं वजाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावयाः वृत्या अमृकं यवयस्ते नमोर्म्ये अथानस्तुतरा भवा उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषारिणे वायातया उपाते गायवाकारं वृणेष्वदोहितर्दिवः रात्रिस्त्वमन्न जिज्ञिषे ओ